हरे ओ शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शिक्षां याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तशिक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसम् अथातः सगुंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासगुंहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथाधिज्यौतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपःसन्धिः वैद्युतःसन्धानम् इत्यधिज्यौतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वासन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासगुंहिताः य एवमेता महासगुंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्माद्येन सुवर्गेण लोकेन यश्चन्दसा मृढभो विश्वरूपः छन्दोऽभ्योऽध्यमृताः सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे पितर्शनम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्वम् ब्रह्मणकोशोऽसि मे
ब्रह्मे गोपाया मावहन्ति वितंभाना कुर्वाणा चीरमात्मनः वासाकं सिममदावश्च अन्नभागे च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोजने साधि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा तत्त्वभगप्रविशानि स्वाहा समभगप्रविश स्वाहा तस्मिन् सहस्रशाखे विभगाहं त्वयि हृदये स्वाहा यथा वक्रवदायन्ति यथा मासाहर्जवम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमावद्य स्वा यो वस्तु वरिति वा एता व्याहृतयः तासामुवस्मैतां चतुर्थी माचमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यदेवताः भूरिति वा अयं लोकः भुवदित्यन्तरिक्षं सुभदित्यसौ लोकः महदित्यादित्यः आदित्येन वाव सर्वे लोकामहीयन्त भूरिति वा अग्निः भुवदिति वायुः सुभरित्यादित्यः महदिति चन्द्रमा चन्द्रमसा वाव सर्वाणि ज्योतिपुंसि महीयन्ते भूरिति वारुचः भुवदिति सामानी सुवदिति यजोगुंषि महदिति ब्रह्मा ब्रह्मणामाव सर्वे वेदामहीयन्ते भूरिति वै प्राणः भुवदित्यपानः सुवदिति व्यानः महदित्यन्नम् अन्नेन वाव सर्वे प्राणमहीयन्ते तावादेताश्चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्म सर्वे श्रीदेवाबलिमावहन्ति स यकेशोऽन्तर्हृदयः आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तनदिमावलम्बते सेन्द्रयोनिः यत्र असौ केशान्तो निवर्तते व्यपाव्यते रषकपाले भूरित्यग्नौ प्रतितिष्ठति भुवदिति वायौ सुवदित्यादित्ये महदिति ब्रह्मणि आप्नोति स्वाराद्यम् आप्नोति
विमनसस्पति वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः येतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षं द्योतिषान्तरदिशा अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपकोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् असाध्यात्मम् प्राणोऽव्यानोपानकुदानः समानः चक्षुश्रोत्रं मनोवाग् त्वक्चर्म मातुञ्जग्स्नामास्थिमज्ज एतदभिविधाय विरवोचत् पां संवादितगुं सर्वम् पान्तेनैव पान्तग्नस्पृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिकस्मपाभ्योश्रावयत्याश्रावयन्ति ओमिति सामानिगायन्ति ओमंशोमिति शस्त्राणि शतुम्भन्ति ओमित्यध्वर्यप्रतिगतं प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओ नित्यग्निहोत्रमनुजानाति ओ निति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मोपा प्रभादीः